गिरः पुंसां विमलैः शब्दवारिभिः तमश्चज्ञानजं भिन्नं तस्मै पाणिनये नमः। सुप्रभातं, सर्वेषां स्वागतम्। अद्य अस्मदीयं महत् सौभाग्यं वर्तते यत् अस्माकम् अखिल भारतीय व्याकरणशास्त्र प्रशिक्षण वर्गे कश्चन विशिष्टः विद्वान्, विशिष्टः सामाजिक जनः उपस्थितः अस्ति। एते महोदयाः ये अस्माकं पुरतः विराजमानाः सन्ति, श्रीमन्तः मान्याः दिनेश कामत महोदयाः वर्तन्ते। महोदयाः राष्ट्रीय स्वयंसेवक संघस्य 50 वर्षेभ्यः प्रचारकाः सन्ति। महोदयाः पूर्वं जिला प्रचारकः, विभाग प्रचारकः, अन्ते राष्ट्रीय स्वयंसेवक संघे एव कर्नाटक प्रान्तस्य सह प्रान्त प्रचारक रूपेण दायित्वं निर्वहन्, ततः परं राष्ट्रीय स्वयंसेवक संघस्य योजनया संस्कृत भारत्याम् अखिल भारतीय संगठन मंत्री रूपेण कार्यं कर्तुं समागताः। मया कश्चन प्रचारकः पृष्टः, प्रचारकस्य का परिभाषा भवति? तेनोक्तं प्रचारकः सर्वाणि कार्याणि करोति, केवलं कार्यत्रयं न करोति। तानि कार्याणि कानि? सः विवाहं न करोति, सः स्वगृहे न वसति, अनन्तरं सः उद्योगं न करोति। स्वगृहे किमर्थं न वसति? यतोहि तेन राष्ट्रस्य कार्यं करणीयं भवति। विवाहं किमर्थं न करोति? यतोहि सर्वः अपि समयः राष्ट्राय देयः भवति। पुनः उद्योगस्य आवश्यकता न भवति, यतोहि सम्पूर्णे अपि राष्ट्रे भ्रमणीयं भवति, राष्ट्राय सर्वं करणीयं भवति। अतः स्वस्मै स्वल्पं समाजाय सर्वस्वं, राष्ट्राय इदं राष्ट्राय इदं न मम इति धिया ये सर्वदा कार्यं कुर्वाणाः भवन्ति। तादृशाः एते महान्तः तपस्विनः सन्यासिनः सन्ति। आचार्याः दिनेश कामत महोदयाः संस्कृत भारती यत् संगठनमस्ति तस्य संगठनस्य अखिल भारतीय संगठन मंत्री रूपेण कार्यं कुर्वाणाः सन्ति। एतेषां प्रवासः सकले अपि भारते संस्कृत कार्याय भवति। अथ च भारत देशात् बहिः अपि बहुषु देशेषु एतेषां प्रवासः भवति। संस्कृत कार्य निमित्तम् एते सर्वत्र गच्छन्तः भवन्ति, प्रवासार्थं गच्छन्ति, संस्कृतस्य प्रचारं प्रसारं च कुर्वन्ति। संस्कृतम् अतिरिच्य यानि कानि अपि क्षेत्राणि सन्ति तत्रापि संस्कृतस्य वक्तारः सन्ति, संस्कृतस्य कार्यकर्तारः सन्ति। IT क्षेत्रं भवतु वा, मेडिकल क्षेत्रं भवतु वा, अन्यानि यानि कानि अपि समाजस्य क्षेत्राणि सन्ति, तत्र संस्कृतस्य वक्तारः इदानीम् अस्माभिः दृश्यन्ते। तत्र कारणीभूतमस्ति संस्कृत भारती संगठनं। पुनश्च एतादृशानां महतां विदुषाम्, आचार्याणां, सामाजिक कार्यकर्तॄणां योगदानं तत्र वर्तते। आचार्यान् प्राप्य वयं धन्याः अभूम। पुनश्च अस्मिन् वर्गे एतेषां महतां विदुषां श्रीमतां वयम् अस्मिन् वर्गे हार्दं स्वागतम्, अभिनन्दनं च व्याहरामः। महोदयान् अहं सत्कर्तुम् अत्र अस्माकम् अस्ति परंपरा, काचित् व्यवस्था यत् आगतस्य अतिथेः स्वागतं भवेत्। अहम् अतः अस्माकम् अस्य वर्गस्य राष्ट्रीय संयोजक महोदयान् प्रार्थये यत् स्यूतप्रदानेन महोदयानां स्वागतं करोतु। पुनश्च अस्माकं वर्ग संयोजकाः प्रोफेसर विष्णुकांत पांडे महोदयाः मालया महोदयानां स्वागतं कुर्वन्तु। आचार्याः चंद्रशेखर भट्ट महोदयाः अनेन आगच्छन्तु। जयपुर परिसरे महोदयानां हार्दं स्वागतम्, अभिनन्दनं च वर्तते। इदानीम् अहम् औपचारिकं किञ्चित् स्वागतीकर्तुम् अस्माकं वर्ग संयोजकान्, महान्तः विद्वांसः, वैयाकरणाः
प्रोफेसर विष्णुकांत पांडे महोदयाः सादरम् आह्वयन्ति। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। परम सम्माननीयाः संस्कृत भारत्याः अखिल भारतीय संगठन मंत्रिणः अद्यतन युगस्य ऋषयः अथ च प्राच्य प्रतीच्य उभयविध विद्या विचक्षणाः संस्कृतस्य संस्कृतेश्च रक्षणाय तावत् कृतसंकल्पाः मान्यमान्याः संपूर्णेऽपि भारते संस्कृतस्य संस्कृतेश्च विकासः कथं भवेत् इति देशस्य अस्माकम् उन्नतिः कथं स्यात् इति चिन्तयन्तः आचार्याः सूर्यसदृशाः अन्वर्थनामानः आचार्य दिनेश कामत महोदयाः अद्य अस्माकं समेषां सौभाग्यात् महत् सौभाग्यात् एते अत्र सम्प्राप्ताः सन्ति। तथा च अस्य सम्पूर्णस्यापि अखिल भारत स्तरे वर्गस्य संयोजकाः अस्माकं समेषां अस्माकम् अनुजाः आचार्य कुलदीप शर्माणः तथैव अस्माकं मित्राणि मित्रमणयः आचार्य चंद्रशेखर भट्ट महोदयाः तथा च विद्याशाखायाः समीपी आचार्याः प्रियांश छात्राश्च। मान्याः महत् इदं तावत् अस्माकं समेषां सौभाग्यमस्ति। मया बारं बारम् उच्यते यत् अस्माकं किमपि कश्चन विशिष्टः संयोगः विद्यते यत् अत्र तावत् ये अध्यापयितुम् आचार्याः समागच्छन्तः वर्तन्ते येषाम् आचार्याणां विशिष्टम् उद्बोधनं जातम् अच्च विशिष्टम् उद्बोधनं भविष्यति। ते समेपि महान्तः आचार्याः तथैव अस्माकं समेषां संस्कृतसमाजस्य तावत् कुलभूषणाः इदानीम् आचार्य दिनेश कामत महोदयाः भवतः सर्वान् उपदेष्टुं भवतां समेषां तथा कथं इतोपि विकासः भवेत् इति एतदर्थम् एते अत्र सौभाग्यात् सम्प्राप्ताः सन्ति। अतः एतान् सूर्यसदृशान् अन्वर्थ नामानः आचार्य दिनेश कामत महोदयान् प्राप्य नूनमेव अयं परिसरः धन्यताम् अनुभवति। अतः हृदयेन कुलपति महोदयानां पक्षतः अच्च अस्माकं निदेशक पक्षतः अच्च अखिल भारत स्तरे ये संयोजकाः सन्ति आचार्याः कुलदीप शर्माणः तत्पक्षतः अस्माकं व्याकरण विद्याशाखा पक्षतः एतेषाम् आचार्याणां हार्दिकं स्वागतम् अभिनन्दनं वयं कर्तलध्वनिना कुर्मः। कुलदीप शर्मा महोदयानाम् एव तावत् अच्च अस्माकं तथा च एते नरेश सिंह महोदयानां तावत् इच्छया मम इच्छया एते अद्य तावत् सौभाग्यात् सम्प्राप्ताः सन्ति। अतः साक्षात् एव तावत् एता प्रणतिपूर्वकं मम निवेदनमस्ति यत् एते साक्षात् आशीर्वचसा इदानीम् अस्मान् सर्वान् तावत् कृतार्थी कुर्वन्तु। इदानीम् आचार्याः दिनेश कामत महोदयाः आदरणीयाः ज्येष्ठाः आत्मीयाः छात्राः, मया कथं भवितव्यम् इति परिचयसमये स्वागतसमये ते उक्तवन्तः। तथा भवितुं प्रयासं करोमि। भवन्तः सर्वेपि
वैयाकरणाः शास्त्राध्ययने रताः। अत्र प्रौढमनोरमा ग्रन्थं दृष्ट्वा एव अहं भयभीतः। अहं तु वैयाकरणः नास्मि, भाषाज्ञः अपि नास्मि। संस्कृतक्षेत्रे सङ्घसूचनानुगुणम् 18 वर्षपूर्वम् अहं प्रविष्टवान्। ततः पूर्वं कदापि अहं संस्कृतं न पठितवान्। विद्यालये महाविद्यालये संस्कृतछात्रः न आसम्। संस्कृतभारतीं प्रविष्टवान्। संस्कृतभारत्यां सर्वे संस्कृतेन सम्भाषणं कुर्वन्ति। अहं यस्मिन् दिने प्रविष्टवान् तस्मिन् दिने एव अहं सङ्घप्रचारकः अस्मि, पूर्णकालिकः अस्मि, पूर्णसमयं ददाति एषः इति मत्वा मम कृते अखिलभारतसङ्घटनमन्त्री इति दायित्वं दत्तवन्तः। अहम् अखिलभारतसङ्घटनमन्त्री तु अस्मि, किन्तु मुखे किञ्चिदपि भाषा नास्ति। संस्कृतभाषा ज्ञातव्या चेत् व्याकरणं सर्वप्रथमं पठनीयम् इति जनाः वदन्ति। भाषा अध्ययने सर्वप्रथमं तु रटनं। रामः रामो रामाः, बङ्गाले तु नरः नरौ नराः इति। तत्रापि सेक्युलरिजं, रामस्य नाम मा भवतु इति शताधिकवर्षपूर्वमेव तत्र नरः नरौ नराः। अत्र रमा रमे रमाः, तत्र बङ्गाले रमा रमे रमाः न, लता लते लताः, सेक्युलर् इति। अहं मम जीवने कदापि रटनं न कृतवान्। रामः रामौ रामाः मां व्याकरणात् रक्षन्तु इति अहं प्रार्थनां न कृतवान्। अहं केवलं श्रुतवान्। संस्कृतभारत्यां लघु लघु बालाः अपि संस्कृतेन सम्भाषणं कुर्वन्ति। एवं श्रवणं भाषणं श्रुतवान्। श्रुत्वा श्रुत्वा भाषणं कर्तुं प्रयासं कृतवान्, किन्तु मुखे धारा प्रवाहिता न आसीत्। मां दृष्ट्वा एकः जनार्दन हेगडे इति, जनार्दन हेगडे कः इत्युक्ते सम्भाषणसन्देशः इति पत्रिका अस्ति, पत्रिकायाः सम्पादकः। कर्णाटके बेङ्गळूरुनगरे तस्य केन्द्रं। सः माम् उक्तवान्, भोः भवतः मुखात् एवमेव भवान् सम्भाषणं करोति चेत् भाषा धारा प्रवाहिता नागच्छति, धारा प्रवाहितया न भवति। भाषा आगन्तव्या चेत् सम्यक् संस्कृतेन एव चिन्तनं करणीयम्। भवतः मातृभाषा कोङ्कणी अस्ति, कोङ्कणी सम्भाषणसमये कोङ्कण्या चिन्तयति। भवान् कर्णाटके अस्ति इति कारणेन कन्नडभाषामपि जानाति। कन्नडसम्भाषणसमये कन्नडभाषया चिन्तयति। तुळु सम्भाषणसमये तुळुभाषया चिन्तयति। हिंदी सम्भाषणसमये अहं हिन्द्यां विशारदः, किन्तु चिन्तनं कन्नडेन चलति चेत् मुखात् हिंदी नागच्छति। आङ्ग्लभाषायां भवान् इंग्लिश लिटरेचर मध्ये PhD करोति चेदपि भवतः मुखात् आङ्ग्लभाषा न आगच्छति। सत्यं वा? यावत् पर्यन्तं तया भाषया चिन्तनं न कुर्मः मुखात् भाषा न आगच्छति। एकः शास्त्रज्ञः राजारामशुक्ला इति अस्ति। राजारामशुक्लः सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य कुलपतिः आसीत्। बनारस् हिन्दू विश्वविद्यालय, काशी हिन्दू विश्वविद्यालये सः न्यायशास्त्रं पाठयति। शास्त्रज्ञः,
महान् विद्वान्। सः एकवारं वदन् आसीत्, अस्माकं कृते शास्त्रज्ञानां कृते क्लिष्टभाषया सम्भाषणं सरलम्, सरलभाषया सम्भाषणं क्लिष्टतरम् इति सः उक्तवान्। भवन्तः सर्वे शास्त्रज्ञाः, क्लिष्टभाषया भवन्तः सम्भाषणं कर्तुं शक्नुवन्ति, शास्त्रार्थे भवतां पुरतः अन्यः कोऽपि स्थातुं न शक्नोति। सत्यं वा? भवन्तः शास्त्रभाषां जानन्ति, प्रौढमनोरमा भाषां जानन्ति, किन्तु अहं सरलसम्भाषणं करोमि, भवन्तः अपि सरलसम्भाषणं कुर्वन्तु इति वदामि चेत् भवन्तः कर्तुं शक्नुवन्ति वा? भवत्सु के सरल संस्कृतसम्भाषणं कर्तुं शक्नुवन्ति? हस्तमुन्नयन्तु। सर्वे? ओ, उत्तमम्। मम भाषां श्रुत्वा चिन्ता नास्ति। एतावत्पर्यन्तं तौ द्वौ मम एषः एव इन्द्रः चन्द्रः देवेन्द्रः इति उक्तवन्तौ। तदा अहं कस्य विषये वदन्तः सन्ति इति अहम् अत्र तत्र सर्वत्र पश्यन् आसम्। अन्ते साक्षात् सूर्यः अन्ते ते मामेव पश्यन्तः सन्, एषः दिनेशः इति। मम स्तरः कः इति अहं जानामि, भवत्सु अपि केचन जानन्ति, पूर्वं मां दृष्टवन्तः इति केचन सन्ति। महान् सन्तोषः। बान्धवाः, भाषायाः स्तरद्वयम् इति भवन्तः जानन्ति। अहं नूतनं किमपि वक्तुं मम हस्ते नास्ति, किन्तु संस्कृतक्षेत्रे सम्पूर्णदेशे सर्वत्र गच्छामि, जम्मूकश्मीरतः कन्याकुमारी पर्यन्तं, गुजरात् कच्छतः कामरूपपर्यन्तं। कामरूपः इत्युक्ते कुत्र अस्ति? कन्याकुमारी न, कच्छतः कामरूपः इत्युक्ते तत्र तस्यां सीमायाम् अरुणाचलम् अस्ति, किन्तु कामरूपस्य भागः एव अरुणाचलः। किन्तु इदानीम् अरुणाचलराज्यम् इति पृथक् कृतवन्तः। कामरूपः इत्युक्ते असम्। भवन्तः सर्वे संस्कृतज्ञाः, वयं सर्वे संस्कृतज्ञाः। अस्माकं रूप्यकाणां नोट् कोशे अस्ति वा? अत्र नास्ति, प्रकोष्ठे अस्ति। अनन्तरं तद् एकवारं स्वीकुर्वन्तु, स्वीकृत्य पश्यन्तु, गणनां कुर्वन्तु, तत्र कति भाषाः सन्ति? 13 इति भगिनी उक्तवती। 15 इतोपि। अनन्तरं गणनां कुर्वन्तु, कति भाषाः सन्ति? 17 भाषाः सन्ति। ताः काः भाषाः? तासां नामानि कानि? जाले न द्रष्टव्यम्, इंटरनेट मध्ये न द्रष्टव्यम्, किन्तु ताः भाषाः काः? तासां लिपयः, एकैकभाषायाः लिपिः अस्ति। लिपिं दृष्ट्वा एषा का भाषा? तत्र देवनागरी लिप्यां कतिचन भाषाः सन्ति। देवनागरी लिप्यां काः भाषाः भवितुम् अर्हन्ति? वदन्तु। हिंदी अस्ति, संस्कृतम् अस्ति, मराठी,
तत्र नेपाली अस्ति वा? नास्ति। हा, नेपाली अस्तु। अनन्तरं गुर्जरभाषा, गुर्जरलिपि अस्ति, देवनागर्यां नास्ति। देवनागरी इव अस्ति। यः देवनागरीं जानाति सः गुजरातीं पठितुं शक्नोति, किन्तु गुजराती भाषा देवनागरी नास्ति, गुजराती लिपिः। बङ्गलिपिः अस्ति, गुरुमुखी लिपिः अस्ति। गुरुमुखी भाषा, गुरुमुखी लिपिः भाषा पंजाबी। एवं भारतीय भाषाः काः? वयं सर्वे भाषाक्षेत्रे अग्रे इदानीमेव इति न वदन्नस्मि, दिग्गजाः शास्त्रज्ञाः अग्रे इदानीम् एते चन्द्रशेखरभट्टाः इत्यादि भाषाक्षेत्रे दिग्गजाः। किन्तु अग्रे अग्रे इत्युक्ते 30-40 वर्षानन्तरं भवन्तः 60, 65, 70 वर्षीयाः सर्वे हसन्तः सन्ति। अरे अहं 70 वर्षीयः भवितुं न इच्छामि, अहं 20 वर्षीयः, 25। इदानीं 20 वर्षीयाः के के हस्तम् उन्नयन्तु। 1 2 3 4 20 वर्षीयः। अहमपि यदा सङ्घप्रचारकरूपेण गृहं त्यक्त्वा आगतवान्, अनुक्त्वा आगतवान्, तदा अहं 20 वर्षीयः आसम्। भवतः दृष्ट्वा, सर्वान् दृष्ट्वा अहमपि एवम् आसम् इति वयं भाषाक्षेत्रस्य दिग्गजाः भवामः। किमर्थम् इत्युक्ते संस्कृतभाषायाः ज्ञाता सः सर्वभाषाणामपि ज्ञाता भविष्यति। मम अनुभवः, हरि ओम्, मम सर्वत्र मम अनुभवः, अहं तु नित्यप्रवासी अस्मि। मम प्रवासे अहं सर्वदा सर्वत्र सर्वजनैः सह संस्कृतेन वदामि। अधिकं न जानामि, सामान्यतया वदन्ति, कन्नडभाषायां वदन्ति, संस्कृते किं वक्तव्यं भवान् अनुवादं करोतु, तुम्बिद कोड तुळुकुवुदिल्ल इति। संपूर्ण कुंभो न करोति शब्दम् इति। अहं तु अपूर्ण कुंभः, तु शब्दम् अधिकं करोमि। यत्र कुत्रापि गच्छामि, अहम् उदाहरणार्थं बेंगळूरु नगरतः अत्र आगतवान्। बेंगळूरे परह्यः सायंकाले रात्रिपर्यन्तं कार्यक्रमः आसीत् इति कारणेन विमानेन आगतवान् अहं ह्यः। विमानेन आगमनसमये विमाने तु संस्कृतेन एव सम्भाषणं करोमि। पार्श्वे जनाः सर्वे आङ्ग्लभाषया वदन्तः भवन्ति। भवतु, अहम् आङ्ग्लभाषामपि जानामि, किञ्चित् जानामि, किन्तु अहं संस्कृतेन सम्भाषणं करोमि, पश्यामः ते किं कुर्वन्ति इति। मम पार्श्वे एका बालिका उपविष्टवती आसीत्। सा मां पृष्टवती। अहं यदा आरोहणं कृतवान्, मां प्रापयितुं कोऽपि आगतवान् आसीत्। सः अहं प्राप्तवान् वा न वा इति अन्तिमक्षणे अहं प्राप्तवान्। बहु वाहनसम्मर्दः आसीत्। तदर्थं सः माम् अहं प्राप्तवान् वा न वा इति ज्ञातुं सा प्रतीक्षारतः आसीत्। अहं तं दूरवाणीद्वारा विमानस्य आरोहणं कृतवान्। तत्र किं टवर् आसीत्, टवर् कृते किं वदति, गोपुरः आसीत्। तद् इति कारणेन अनुक्षणम् अहं दूरवाण्या सूचितवान्, महोदय अहं प्राप्तवान् अस्मि, भवान् इदानीं गन्तुं शक्नोति इति उक्तवान्। एषा भगिनी सा पृष्टवती, अंकल आर् यू स्पीकिंग संस्कृत? आम्, अहं संस्कृतं वदामि। इस् इट् सो सिम्पल्?
आम संस्कृतं सरलम, नो नो, इट्स ए डिफिकल्ट लैंग्वेज, संस्कृतं बहु क्लिष्टम् अस्ति इति सा उक्तवती। अहम् उक्तवान्, कः वदति क्लिष्टं, संस्कृतं सरलम्। अहं जानामि संस्कृतं क्लिष्टं, प्रौढमनोरमां पश्यामः चेत् भीतिः भवति, किन्तु संस्कृतस्य सरलरूपमपि अस्ति वा न वा? सर्वभाषाणामपि सामान्य संभाषणस्य एकः स्तरः भवति, कोलोक्वियल् लैंग्वेज, ग्राम्य भाषा। तत्र बहु व्याकरणस्य पृष्ठे न गच्छामः, सामान्य शब्दानां प्रयोगं कुर्मः। एकः स्तरः सरलस्तरः भवति, द्वितीयः स्तरः प्रौढस्तरः भवति, ग्रान्थिकी भाषा। इदानीं कन्नडभाषायाम् अस्माकं मूगु, कण्णु, किवि, बायि, कूदलु, एण्णे, अत्र संस्कृतं कुत्र अस्ति? अस्ति वा? किमपि नास्ति। अस्माकं सामान्य संभाषणे कुत्रापि बट्टे, कै, बेरळु, किरिबेरळु, हेब्बेरळु, कालु, एवं एकः सरलः स्तरः। किन्तु कन्नड पुस्तकं पश्यामः चेत् तत्र संस्कृतमेव अस्ति। कर्णाटकस्य राज्यगीतमस्ति, जय भारत जननीय तनुजाते, जय हे कर्णाटक माते। तत्र कुत्र अस्ति कन्नडं? संपूर्णं 100% संस्कृतम्। सर्वभाषासु अपि संस्कृतमेव अस्ति। ते कन्नडम् इति वदन्ति, मराठी, गुजराती, बंगाली, असमिया, ओडिया, अत्र राजस्थाने शेखावाटी, मारवाड़ी इत्यादि वदन्ति, किन्तु सर्वभाषाः अपि संस्कृतजनिताः भाषाः। संस्कृतेन भवान् वदति चेत् जनाः वदन्ति, भाई साहब हम समझ सकते हैं किंतु बोल नहीं सकते। आप क्यों समझ सकते हैं? क्योंकि अनजाने आप संस्कृत जानते हैं। अज्ञात्वा भवन्तः सर्वे संस्कृतं जानन्ति, निरक्षराः अपि संस्कृतं जानन्ति। कथं जानन्ति? वृक्षः, अद्य वृक्षारोपणम् आसीत्, वृक्षः सर्वे जानन्ति। अस्माकं विभिन्न भाषासु विभिन्न शब्दाः स्युः, किन्तु प्रौढभाषा, अस्माकं भाषायाः प्रौढस्तरः तत्र तु वृक्षः एव अस्ति। सर्वभाषासु वृक्षः। जनः, जन गण मन अधिनायक जय हे, संपूर्णं संस्कृतमयम्। वस्त्रालयः, नेत्रालयः, दन्तचिकित्सालयः, दन्तवैद्यः, सर्वे जानन्ति। मार्गः, भवनं, लोकसभा, निर्वाचनं, राज्यसभा, विधानसभा, ग्राम पंचायती, संपूर्णं संस्कृतम्। हस्तः, पादः, पादरक्षा, देवालयः, विद्यालयः, छात्रावासः, गुरुः, शिष्यः, बालकः, बालिका, केशः, तैलम्, संस्कृतमयम्। सर्वभाषासु संस्कृतमेव अस्ति। अहं यदा संस्कृतम् उक्तवान्, सा उक्तवती, नो नो, इट इज ए डिफिकल्ट लैंग्वेज, संस्कृतं बहु कठिनम्। अनन्तरं सा उक्तवती, यू आर ए संस्कृत पंडित, स्कॉलर इति। अहं किं पंडितः, केवलं वदामि, अहम् एकमपि ग्रन्थं न पठितवान्, सामान्य संभाषणं। किन्तु मम भाषा शुद्धा अस्ति वा न वा? नाना भवन् व्याकरण दृष्ट्या भवता भाषा अशुद्धा,
वैयाकरणाः प्रारम्भे संस्कृतभारत्यां सम्भाषणशिबिरम् इति चलति, इदानीमपि चलति। तत्र यः कोऽपि प्रविशति प्रथमं सम्भाषणशिबिरं प्रविशति। घण्टाद्वयं ददातु, 10 दिवसेषु भवान् संस्कृतेन सम्भाषणं कर्तुं शक्नोति। पूर्वज्ञानस्य आवश्यकता अनिवार्या नास्ति इति वदन्ति। अहं तत्र प्रविष्टवान्। घण्टाद्वयं 10 दिनानि कथं पाठयन्ति? 10 वर्षाणि संस्कृतं पठन्ति। शास्त्री आचार्य, शिक्षा शास्त्री, शिक्षा आचार्य, विद्यावारिधिः कृत्वा अपि संस्कृतेन सम्भाषणं न कुर्वन्ति तादृशाः तदा। इदानीं न सन्ति, इदानीं सर्वे धाराप्रवाहं वदन्ति, किन्तु तदा तादृशाः आसन्। विश्वविद्यालयेषु प्राध्यापकाः भवन्ति, संस्कृतं न वदन्ति। किमर्थं? ते न जानन्ति वा? ते शास्त्रं जानन्ति, किन्तु मुखे भाषा नास्ति। संस्कृत विश्वविद्यालयः, किन्तु सर्वेषां सम्भाषणम् अन्यभाषा। कुत्रापि गच्छति चेत् मलयाळं श्रूयते, कुत्रापि काक्बराक् इति भाषा श्रूयते। कुत्र काक्बराक् भाषा? काक्बराक् इति भाषा कुत्र श्रूयते? संस्थानस्य परिसरे। त्रिपुरा राज्यस्य तत्र वनवासिनः ये सन्ति, त्रिपुरा राज्यस्य मूलभाषा काक्बराक्। जनाः संस्कृत विश्वविद्यालये पठन्तः सन्ति, किन्तु परस्परं काक्बराक् भाषा, बङ्गभाषा। संस्कृत इदानीम् आङ्ग्ल विश्वविद्यालयं न वदन् अस्मि। आङ्ग्लमाध्यमस्य सामान्यविद्यालयः, नर्सरी, LKG UKG पठन्ति, प्री नर्सरीं पठन्ति बालाः। तत्र अन्यभाषा निषिद्धा। बालाः आङ्ग्लभाषया सम्भाषणं कुर्वन्ति। कथं? जनार्दन हेगडे वर्यः माम् उक्तवान्, नर्सरी विद्यालये बालवाडी मध्ये लघुबालाः ते आङ्ग्लभाषया सम्भाषणं कुर्वन्ति। भवान् अखिल भारत संघटनमन्त्री, किन्तु संस्कृतेन न। भवान् मध्ये मध्ये किञ्चित् कन्नड शब्दं योजयित्वा अन्यभाषा आङ्ग्लभाषा प्रयोगं कृत्वा वदन्नस्ति। संस्कृतेन चिन्तनं, संस्कृतेन भाषणम्। मम कृते प्रौढमनोरमा सूत्रं सः दत्तवान्। संस्कृतेन चिन्तनं, संस्कृतेन भाषणम्। संस्कृतेन पाठनं, संस्कृताय जीवनं। संस्कृतेन जीवनम् इति न उक्तवान्। संस्कृतेन जीवनं, सर्वे संस्कृत से रोजी रोटी, तो हम तो इसीलिए ही पढ़ रहे हैं, रोजी रोटी के लिए। किन्तु सः उक्तवान् संस्कृतेन चिन्तनम्, एवं दर्शितवान्। एवं संस्कृतेन चिन्तनं, संस्कृतेन भाषणं, संस्कृतेन पाठनं, संस्कृताय जीवनम् इति हस्तम् एवं कृतवान्। तस्मिन् क्षणे अहं संस्कृतेन चिन्तनस्य प्रारम्भं कृतवान्। यावत् पर्यन्तं चिन्तनं संस्कृतेन न भवति, मुखात् भाषा न आगच्छति। वयं सर्वे शास्त्रज्ञाः। संस्कृतं मम जीवनस्य केन्द्रबिन्दु संस्कृतम् इति वयं स्वीकृतवन्तः। अस्यां वयसि एव 20, we are in our teens, 20-21 मध्ये एव वयं स्मः। इदानीमेव अस्माभिः निश्चयः, सङ्कल्पः करणीयः।
अहं धनस्य पृष्ठे न गच्छामि। भवान् शास्त्रस्य पृष्ठे गच्छतु, भवते संपूर्णे विश्वे भवते मौल्यं भवति। संपूर्ण विश्वे भवान् धनस्य पृष्ठे गच्छतु। इदानीं संस्कृतक्षेत्रे वयं पश्यामः, यं कमपि पश्यतु, सः आचार्यं कृतवान्, शिक्षाचार्यं कृतवान्, अन्यत् कृतवान्, नेट् कृतवान्, सेट् कृतवान्, टेट् कृतवान्, येट् कृतवान्, सर्वं कृतवान् अस्ति, तदेव कृतवान् अस्ति। एकं किमपि एकं सूत्रं भवान् किञ्चित् तस्य संपूर्ण विवरणं साङ्गोपाङ्गम् एक अन्यत् न, केवलं भवता नाम्नः व्युत्पत्तिं भवान् सूचयतु, वदतु, कथं शब्दस्य व्युत्पत्तिः जाता, भवान् वदतु इति पृच्छतु जनाः। किन्तु नेट् मध्ये सः नेट् न JRF गोल्ड मेडलिस्ट न, वास्तविकम् अहं वदन् अस्मि, अहं सर्वत्र पश्यन् अस्मि संस्कृतक्षेत्रे। किन्तु यः भवान् शास्त्रं जानाति, सर्वत्र भवते डिमाण्ड् अस्ति। विश्वस्य विभिन्नेभ्यः देशेभ्यः अपि अहं गतवान् अस्मि। संस्कृतभारत्याः कार्यं भारतात् बहिः 27 देशेषु अस्ति। अमेरिका मध्ये अस्ति, केनडा मध्ये अस्ति, UK मध्ये अस्ति, जर्मनी मध्ये अस्ति, ऐर्लैंड मध्ये अस्ति, दुबाई, अबुधाबी, सऊदी अरेबिया, यवन देशेषु अस्ति, ऑस्ट्रेलिया, न्यूजीलैंड मध्ये अस्ति। विभिन्न देशेषु जनाः संस्कृतस्य अध्ययनं कुर्वन्तः सन्ति। शास्त्राणाम् अध्ययनं करणीयम् इति ते प्रयासरताः सन्ति। भारतात् बहिः in 254 universities outside India, 40 देशेषु संस्कृतं पठन्ति। किं तेषां कृते रोजी रोटी कुत्र अस्ति? संस्कृतपठनेन अमेरिका देशस्य जनः हार्वर्ड मध्ये संस्कृतं पठति, केम्ब्रिड्ज् मध्ये संस्कृतं पठति, ऑक्सफोर्ड मध्ये पठति, बीजिंग मध्ये पठति, चैना देशे संस्कृतस्य अध्ययनं चलति। तस्य कृते कः लाभः? केवलं शास्त्रं ज्ञातुं पठन्ति। आङ्ग्लभाषा अस्ति, आङ्ग्लव्याकरणं ज्ञातव्यं चेत् संस्कृतम् अवगच्छतु, आङ्ग्लभाषामपि भवान् अवगन्तुं शक्नोति। सेंट जेम्स इंडिपेंडेंट स्कूल इति अस्ति, लंडन नगरे अस्ति, इंग्लैंड देशे। तस्य विद्यालयस्य जालपुटे वेबसाइट मध्ये ते वदन्ति, वी हैव मेड संस्कृत अ कंपल्सरी सब्जेक्ट। संस्कृतम् एक अनिवार्य विषय रूपेण अस्माकं विद्यालये वयं स्थापितवन्तः, बिकॉज इट हेल्प्स स्टूडेंट्स ग्रास्प मैथमेटिक्स। संस्कृतस्य अवगमनेन गणितस्य, सायन्स्, विज्ञानस्य and all the Indo-European languages better. सर्वभारतीय भाषाणां तथा ऐरोप्य भाषाणां अवगमनं सरलतया भवति इति सः लिखितवान् अस्ति। अहम् एवमेव चिन्तितवान्, कथं ऐरोप्य भाषाणाम्, इंग्लिश भाषा उदाहरणं, वयं तु इंग्लिश जानीमः, आङ्ग्लभाषायाः अवगमनं संस्कृतस्य सम्यक् अवगमनेन आङ्ग्लभाषायाः अवगमनं भवति, कथं भवितुम् अर्हति इति अहम् एवमेव चिन्तयन् आसम्। दृष्टवान् आङ्ग्लभाषायाम् उदाहरणार्थम् अस्माकं वर्णमालायां क ख ग घ ङ, कतः पूर्वम् अनुस्वारः आगच्छति चेत् तस्य उच्चारणं ङ इति भवति। क ख ग घ कतः पूर्वम्, उदाहरणार्थम् अंकः, कतः पूर्वम् अनुस्वारः क ख ग घ ङ, अंकः।
इति भवति सत्यं खलु आङ्ग्लभाषायामपि करेक्ट तस्य विरुद्धात्मक शब्दः इनकरेक्ट एन् अस्ति इत्युक्ते क ख ग ग ङ कृते आङ्ग्लभाषायाम् एन् तदर्थं करेक्ट इनकरेक्ट तदेव ट ठ ड ढ न ट ठ ड ढ न ट ठ ड ढतः पूर्वं यदि अनुस्वारः भवति डिफरेंट इनडिफरेंट ऐ एन् आगच्छति तदेव प फ ब भ म तथा पूर्वं पॉसिबल इम्पॉसिबल नास्ति इम्पॉसिबल ऐ एम् अस्ति तत्र एम् किमर्थम् उपरि इनडिफरेंट इनकरेक्ट इम्पॉसिबल किमर्थम् इम् प फ ब भ म अस्ति तस्य सूत्रं भवन्तः वदन्तु अहं व्यावहारिकं यद् श्रुतवान् दृष्टवान् अस्मि तद् वदन् अस्मि तस्य सूत्राणि अत्र सन्ति शास्त्रग्रन्थेषु पश्यन्तु अहं तु सूत्रं न जानामि किन्तु अन्यान्य भाषासु उच्चारणम् अहं केवलं तत्र इति न सर्वभाषासु सः मैंडरिन वा वदेत् मैंडरिन भाषायाः मैंडरिन ड MANDA मैंडरिन इति चैनी भाषा मैंडरिन किन्तु मैंड ट ठ ड ड न मैन MAMD नास्ति MAND अस्ति रिपेरेबल तस्य विरुद्धात्मक शब्दः यद्यपि अयन् किन्तु उच्चारणम् इर्रिपेरेबल इति भवति तस्य सूत्रः कः रकारस्य सूत्रः निश्चयेन स्यात् तत्र यन् नास्ति यम् नास्ति IRR इति एव लिखन्ति इर्रिपेरेबल चिन्तयन्तु इत्युक्ते अस्माकं संस्कृतभाषा अत्यन्तं वैज्ञानिकी भाषा व्युत्पत्तिः वैज्ञानिकी व्युत्पत्तिः एवमेव नास्ति एकैक शब्दः अपि इट्स ए फार्मुला डिराइव्ड 2H2O plus O2 is equal to 2H2 plus O2 is equal to 2H2O. आम्लजनकं जलजनकं द्विगुणितम् आम्लजनकं एकगुणितं योजयति चेत् 2H2O द्विगुणितं जलं भविष्यति इति रसायनशास्त्रस्य सूत्रम् तथा एव प्रत्येकं शब्दस्य निर्माणमस्ति अहं तु पश्यन् अस्मि एकैकमपि किञ्चित् किञ्चित् तत्र तत्र शृणोमि पश्यामि निश्चयेन कथं निर्माणं कस्यापि नाम शृणोमि यदि तस्य नाम्नः व्युत्पत्तिम् अवगच्छामि अहं सन्तोषम् अनुभवामि कीदृशः शब्दः कीदृशं नाम बान्धवाः वयं सर्वे शास्त्रज्ञाः शास्त्रस्य मौलिकम् अध्ययनं स्यात् तलस्पर्शी अध्ययनं स्यात् वयं तु अत्यन्तं सरल संस्कृतं पठामः पाठयामः संस्कृतभारत्यां किमर्थम् इत्युक्ते भाषा सरला इति जनानां मनसि भवति चेत् ते प्रविशन्ति पठन्ति इदानीं घण्टाद्वयं ददातु 10 दिवसेषु भवान् संस्कृतेन सम्भाषणं कर्तुं शक्नोति इति यः कोऽपि प्रविशति सा आगमनानन्तरम् अत्र इदानीं व्याकरणं पाठयन्ति इति चिन्तयन् आगच्छति
अन्यभाषया पाठयन्ति, सामान्यतया संस्कृतम् अन्यमाध्यमेन पाठ्यते इति आगच्छन्ति, किन्तु अत्र व्याकरणमपि नास्ति, अन्यभाषा माध्यममपि नास्ति। वयं मम नाम, जनाः स्वनाम एव इच्छन्ति सर्वे अपि। तत्र अत्र न अस्माकं महाविद्यालयस्य उत्पीठिका डेस्क मध्ये पश्यन्तु, सर्वे अपि स्वनाम लिखन्ति तत्र। सत्यं वा? पुस्तकम् उद्घाट्य पश्यतु, स्वहस्ताङ्कनम् अस्ति, अग्रे पृष्ठे अधः सर्वत्र हस्ताङ्कनं। मम मम हस्ताङ्कनं कीदृशम् इत्युक्ते जनाः अत्यधिकं स्वनाम इच्छन्ति। तदर्थं वयं मम नाम इति अहं पाठयामि। मम नाम दिनेशः, भवतः नाम किम् इति पृच्छामि। भवान् किं वदति? पश्यतु, अहं तस्मै पाठितवान् मम नाम दिनेशः, दिनेशः इति पाठितवान्, किन्तु सः किं वदन् अस्ति? मम नाम दिनेशः, भवतः नाम किम्? पश्यतु, सौम्यः स्वनाम वदन् अस्ति, मम नाम दिनेशः इति न वदन् अस्ति सः। इत्युक्ते सः स्वस्य नाम एव इच्छति। तदर्थं तदेव पाठयामः वयं प्रारम्भे, तस्य नाम मम नाम इति। एवं तस्य विश्वासः भवति, अरे संस्कृतम्, अरे ये तो सरल है, मम नाम इति। अनन्तरं तस्य नाम किम्? तस्य नाम किम्? तस्य नाम शिखरः। सीकरः वा शिखरः? शिखरः। अत्र सीकर इति अस्ति जयपुर समीपे न वा? एकः सीकर इति अस्ति। भवान् शिखरः कुतः अस्ति? लक्ष्मणप्रदेशे। द्रष्टुं भवान् किञ्चित् राजस्थानी इव दृश्यते, कर्णाटकीयः इव दृश्यते न वा? कन्नडीयः इति अहं चिन्तितवान्। तस्य नाम शिखरः, एतस्य नाम किम्? अक्षयः। पश्यतु, एतस्य तस्य मम भवतः, एवं संस्कृतं सरलम्। द्वितीयं संस्कृतं साध्यं। कुत्र साध्यं? कक्षायां संस्कृतं संस्कृतमाध्यमेन साध्यं वयं कुर्मः। संस्कृतं गृहे अपि साध्यं। लघु लघु बालाः अपि वदन्ति गृहे अपि साध्यम्। आपणं गत्वा अहं दन्तकूर्चं ददातु, किञ्चित् अभिनयः अपि आवश्यकः। केवलं दन्तकूर्चं ददातु इति कोऽपि न वदति, महोदय मम कृते दन्तकूर्चः आवश्यकः। अनुक्षणं सः टूथपेस्ट वा दर्शयति, टूथब्रश् न चेदपि टूथपेस्ट वा दर्शयति। न न न, एतत्तु दन्तफेनकं, मम कृते दन्तकूर्चः आवश्यकः। अनुक्षणं सः तु वाणिज्यार्थमस्ति, सः ब्रश् ददाति एव। एवम् आपणे संस्कृतं साध्यं, छात्रावासे संस्कृतं साध्यं, समाजे संस्कृतं साध्यम्। अग्रे संस्कृतम् अनिवार्यम्। संस्कृत इज सिंपल, संस्कृत इज पॉसिबल, संस्कृत इज इंडिस्पेंसिबल। तत् करणीयमस्ति, अग्रे भविष्यति। किन्तु प्रथमघट्टः संस्कृतं सरलम्, द्वितीयघट्टः संस्कृतं साध्यम्। संस्कृतम् अस्माकं शास्त्रज्ञानां दायित्वम्। अग्रे भाषा रक्षणीया, रक्षणं सूत्रद्वारा एव भविष्यति, भाषायाः रक्षणम्। तदर्थं सूत्रं, सूत्रस्य भाष्यं, सूत्रस्य व्याख्यानं। सूत्रं तु लघु, किन्तु तस्य अर्थः किमपि। एकः श्लोकः श्रुतवान्, विश्वतोमुखम् इति अस्ति खलु। न अल्पाक्षरम् असन्दिग्धं सारवत् विश्वतोमुखम् इत्युक्ते एतावान् विचारः लघु एकसूत्रे भवति। तदर्थं सूत्रस्य अध्ययनम्। इदानीं लेटेस्ट् अत्यन्तम् आधुनिकम् उदाहरणं वदामि।
इदानीं कंप्यूटर् क्षेत्रे सङ्गणक युगे वयं स्मः, सर्वमपि सङ्गणकमयम्। इदानीं सङ्गणके सङ्गणकाय संस्कृतम् इति जनाः वदन्तः सन्ति, किन्तु तस्मिन् विषये भवन्तः किञ्चित् चिन्तयन्तु। सङ्गणकस्य शास्त्रमपि अवगत्य कथं कथं सूत्राणि सङ्गणके स्थापनीयानि इति भवन्तः चिन्तयन्तु। भवतां दायित्वं। सङ्गणकस्य भाषा बैनरी लैंग्वेज, अस्माकं भाषा अपि छन्दशास्त्रानुगुणं तु बैनरी एव अस्ति। लघु गुरु वर्णः यः कोऽपि स्यात्, नो चेत् लघु भविष्यति, नो चेत् गुरुः भविष्यति। यदि तस्य अन्वयनं सङ्गणके भवति किं साधयितुं न शक्नुमः। किन्तु केवलं मनोरमा ज्ञानमेव न, सङ्गणकस्य अपि तस्य अपि ज्ञानम् आवश्यकम्। ते केवलं सङ्गणकक्षेत्रे तज्ञाः, किन्तु ते छन्दशास्त्रं किमपि न जानन्ति, व्याकरणं न जानन्ति। वयं तस्मिन् क्षेत्रे अग्रे गच्छामः चेत् शास्त्रस्य तलस्पर्शी अध्ययनं स्यात्। आधुनिकयुगे एकः अमेरिका देशे अस्माकं कार्यकर्ता, सः सम्यक् सङ्गणकं जानाति, संस्कृतभारत्याः सम्पर्के आगतवान्, अनन्तरं संस्कृतस्य अध्ययनं कृतवान्। सः सङ्गणक संस्कृत शब्दकोशः इति रचितवान् अस्ति। 2000 शब्दाः सङ्गणके उपयुक्तशब्दाः, सर्फ् इति वदामः। तस्य सर्फ् कृते कः शब्दः, शास्त्ररीत्या शास्त्रीयशब्दरचनां कृतवान् अस्ति। तत्र धातुः, प्रत्ययः, उपसर्गः एतेषां योजनेन तस्य गुणं दृष्ट्वा एव शब्दस्य रचना। IIIT इंडियन इंस्टीट्यूट ऑफ इंफॉर्मेशन टेक्नोलॉजी भाग्यनगरं हैदराबाद जनाः प्रकाशितवन्तः सङ्गणक संस्कृत शब्दकोशः। बान्धवाः, वयं शास्त्राध्ययनम् एवं कुर्मः। एषः एक महान् वर्गः इति अहं चिन्तयामि। अत्यन्तं सारभूतः वर्गः एषः। अत्र वयं यत् किमपि प्राप्नुमः, अस्मिन् क्षेत्रे वयं निश्चयेन दिग्गजाः भवामः। तस्यां दिशि गमनार्थम् अत्र मार्गदर्शनं भविष्यति। तथा गच्छामः, किन्तु केवलं तत्र एव न, धनस्य पृष्ठे अगत्वा शास्त्रार्थं, शास्त्राध्ययनार्थं, शास्त्रसंरक्षणार्थं मम जीवनम्। बांसवाड़ा इति अस्ति, राजस्थाने एव चित्तोड क्षेत्रे अस्ति। तत्र एकः विद्वान् मिलितवान् आसीत्। तस्मिन् समये सः 92 वर्षीयः आसीत्। वेदस्य एकशाखा सम्यक् सः जानाति, घनपाठी, विश्वे एकः एव। सः उक्तवान्, इदानीं वेदस्य शाखा तु रक्षणीया। अस्माकं कार्यकर्तारः गत्वा मिलितवन्तः, महोदय वयं वीडियो रेकॉर्डिंग कुर्मः, भवतः किमस्ति, एषः वृद्धः 92 वर्षीयः, वीडियो रेकॉर्डिंग कुर्मः। सः उक्तवान्, नो न, वीडियो रेकॉर्डिंग इत्यादि निषिद्धम्। यः कोऽपि आगच्छति तस्य कृते अहं पाठयामि। शास्त्रज्ञः पाठयितुं सिद्धः, पठितुं जनाः न मिलन्ति। एका शाखा लुप्ता भविष्यति। अध्ययनं करोतु, कर्तुं कोऽपि नास्ति, किन्तु नेट् सेट् यट् सर्वं कर्तुं जनाः मिलन्ति। बहु प्रयासेन तमिळ्नाडुतः वयं 5 जनान् वयं प्रेषितवन्तः। कष्टेन वयम् आनीतवन्तः। ते आगत्य तत्र 6 मासाः तत्रैव भूत्वा किञ्चित् अभ्यासं कृत्वा गतवन्तः। इदानीं सः दिवङ्गतः। कीदृशी स्थितिः? अस्माकम् एका शाखा गच्छति चेत् शास्त्रस्य किञ्चित् एक विभागस्य कोऽपि सम्यक् जानाति, सः गच्छति चेत् एक शास्त्रमेव गतम्,
लुप्तम्। तादृशी स्थितिः अस्ति। भारतं भायां रतम् इति खलु भारतम्। ज्ञान परम्परायाः आधारेण वयं भारतीयाः खलु, किन्तु अस्माकं भारतीय ज्ञानम् अस्माकं शास्त्रेषु अस्ति। शास्त्राणाम् अध्ययनं भवेत्, शास्त्राणां संरक्षणं भवेत्, शास्त्राणां संवर्धनं भवेत्। तादृश शास्त्र संरक्षणस्य संवर्धनस्य दायित्वं मम अस्ति इति वयं सर्वे स्वीकृत्य अध्ययनं कुर्मः, अग्रे गच्छामः, परम्पराम् अग्रे नयामः। सर्वेभ्यः मम अभिनन्दनानि। महोदयानाम् उद्बोधनेन वयं नितराम् उपकृताः अभूम। महोदयानां विषये वक्तुम् इच्छामि यत् आचार्याः स्वकीयां विद्यालयीयां शिक्षां विज्ञानक्षेत्रे कृतवन्तः। पुनः स्वस्य 50 वयसि एते संस्कृतेन भाषणम् आरभन्त। ततः परं संस्कृतेन भाषणं कर्तुं प्रयत्नं कृतवन्तः। इदानीं भवन्तः महोदयानां भाषणं श्रुत्वा अजानन् यत् कथं सरलया भाषया सरलया रीत्या संस्कृतं वक्तुं शक्यते। कुत्रापि स्खलनं नास्ति, कुत्रापि संस्कृतभाषणे भीतिः नास्ति, तथा शब्दप्रयोगे अपि भीतिः नास्ति। कियत् सहजत्वं महोदयानां भाषणे अस्माभिः अभिलक्षितं। पुनश्च एतेषां महान् अनुभवः अस्ति। सम्पूर्णे अपि भारते प्रवासार्थं गच्छन्ति। सम्पूर्णस्यापि भारतस्य संस्कृतिस्थितिं, समाजस्थितिम्, अन्यानि क्षेत्राणि एते जानन्ति। संस्कृतस्य विद्वद्भिः सह, सामान्यजनैः सह, अन्य सामाजिकैः सह, संघाधिकारिभिः सह, नेतृभिः सह, समाजे ये के अपि जनाः वसन्तः सन्ति, सर्वैः सह, धनिकैः सह, निर्धनैः सह मिलन्तः भवन्ति। तैः सह संस्कृतेन सम्भाषणं कुर्वन्तः भवन्ति। अतः एतेषां जीवनस्य अनुभवः महान् अस्ति। एतादृशान् महतः आचार्यान् सम्प्राप्य अस्माकं परिसरः, अस्माकं वर्गः, वयं च धन्याः अभूम। अतः महोदयानां वयं कृतज्ञतां, महोदयानां कृते वयं कृतज्ञतां ज्ञापयामः। भवतां भाषणं श्रुत्वा वयम् उपकृताः अभूम। अस्माकं परिसरस्य शिक्षाशास्त्र विद्याशाखायाः महान्तः आचार्याः, संस्कृतसेवकाः, निदेशकाः, अद्य आचार्याः ये संस्कृताय सर्वदा दत्तचित्ताः सन्ति। आचार्याः YS रमेश महोदयाः सादरं प्रार्थ्यन्ते यत् औपचारिकं धन्यवादं विज्ञापयन्तु। सर्वेभ्यो नमः। महतः सौभाग्यस्य अयं दिवसः। अस्माकम् अस्य वर्गस्य ये छात्राः भवन्तः शास्त्र अध्येतारः सन्ति, भवतां सौभाग्यमस्ति एतादृशाः युववृद्धाः ज्येष्ठ इत्यर्थः। वृद्धशब्दः ज्येष्ठार्थे अस्ति श्रीमन्, अतः ज्येष्ठ। पश्यतु, शब्दश्रवणमात्रेणैव ते अतीव लज्जाम् अनुभवन्ति। तादृशाः युवानः अत्र समुपस्थिताः। कार्यान्तरेण राजस्थानं जयपुरं प्राप्तवन्तः। वयं प्रार्थितवन्तः अत्र आगन्तुं। तर्हि अस्मिन् शुभे दिवसे प्रातः एव अत्र उपस्थिताः। प्रथमकालांशः भवतां कृते अत्यन्तं पाथेयरूपेण जीवने यत् भवद्भिः करणीयम्, इतः परं शास्त्रज्ञानेन भवन्तः संस्कृतभाषायाः कथं
वयं लोकव्यवहारे आनेतुं शक्नुमः। तदर्थमपि एते स्वानुभवपूर्वकं भाषणं दत्त्वा भवतः सर्वानपि प्रेरितवन्तः। एते लोकसञ्चारिणः सन्ति। वयं नारदस्य विषये वदामः त्रिलोकसञ्चारी। एतेपि तादृशाः एव सन्ति बहुत्र। स लोककल्याणार्थमेव नारदस्य तत् पात्रमासीत्। भवतामपि संस्कृतकल्याणार्थम् एवं प्रेरणास्पदं भाषणं, प्रेरणास्पदं तत्र चिन्तनं पश्यतु। एतेषां भाषणं त्यजन्तु, सर्वोऽपि भाषते इत्यपि वयं स्वीकर्तुं शक्नुमः, परन्तु चिन्तनाय एकः कीटः भवतां मस्तिष्के आरोपितः, कीटः उपस्थापितः। सः कीटः इदानीं भवतां मस्तिष्कं किं किं करोति इति वयं वक्तुं न शक्नुमः। यदि भवन्तः सम्यक् श्रुतवन्तः तर्हि तस्य कीटस्य महान् तत्र प्रभावः अस्ति। कीटेन दष्टः। अतः तादृशाः इमे वस्तुतः लोकस्य दर्शनेन, विभिन्नेषु लोकेषु गमनेन महान् अनुभवः आगच्छति, न तु ग्रन्थपठनेन। ग्रन्थपठनेन यावत् ज्ञानं भवति तत्तु भवत्येव, परन्तु तत् ज्ञानं यदि विकासं प्राप्स्यति इत्युक्ते लोकसञ्चारः अपेक्षते। लोकानां नाडीम् एते जानन्ति, कथं संस्कृतं प्रति जनान् आकृष्टुं शक्नुमः। तर्हि एकः दिनेश महोदयः एव तत् कार्यं करोति चेत् तद् वयं सर्वे श्लाघं कुर्मः, प्रशंसां कुर्मः, आनन्दम् अनुभवामः। परन्तु सः महोदयः इच्छति एकैकः अपि संस्कृतछात्रः, संस्कृतज्ञः, संस्कृतविद्वान् अथवा शास्त्र अध्येता एवं कार्यं कुर्यात्। तर्हि एकः अपि एकं लोकं प्रेरयति, तर्हि त्रिभुवनेषु अस्माकं कीर्तिः, अस्माकं भाषा, अस्माकं चैतन्यं सर्वदा स्थास्यति इति एतस्य मुख्यम् उद्देश्यमस्ति। अन्यथा अस्मिन् वयसि प्रति ग्रामं गत्वा अथवा प्रति जनं मिलित्वा भाषणस्य आवश्यकता नास्ति, परन्तु तदीय भाषणम् एव अस्माकं कृते पाथेयवदस्ति। तस्य पाथेयस्य रक्षणं करणीयं, स्वादः स्वीकरणीयः। अतः अहं भवतां सर्वेषां प्रतिनिधिर्भूय एतस्मै महोदयाय अहं कार्तज्ञं विनिवेदयामि। एते अत्र आगतवन्तः, अस्मान् बोधितवन्तः, सन्मार्गं दर्शितवन्तः, कस्मिन् मार्गे अस्माभिः यात्रा करणीया इति बोधितवन्तः। अतः एतेभ्यः अहम् अस्य परिसरस्य अद्यतन निदेशकदायित्वरूपेण अपि अहं धन्यवादान् वितरामि। एते पूर्वमपि आगतवन्तः पुरातनभवने, इदानीं नूतने भवने इदं प्रथमतया आगतवन्तः इति। एतस्य भवनस्यापि महत्त्वमस्ति। यदारभ्य तद् भवनम् उद्घाटितं तदारभ्य बहुविधानि कार्याणि जायमानानि सन्ति, बहुविधप्रशिक्षणकार्याणि जायमानानि सन्ति, बहवः छात्राः प्रेर्यमाणाः सन्ति। अतः एतस्य भवनस्य दर्शनं, भवताम् आगमनम् उभयमपि अस्माकं कृते अत्यन्तं सौभाग्याय कल्प्यते इति उक्त्वा भवन्तं पुनः पुनः वयं साधुवादैः कृतज्ञतावचोभिः सभाजयामः। भवन्तः पुनः पुनः आगच्छेयुः, अस्मान् प्रेरयन्तः स्युः, अस्मान् भवद्भिः सह नयन्तु इति उक्त्वा अहं विरमामि। भवद्भ्यः सर्वेभ्यः अपि भवतः सर्वान् अपि अभिनन्दामि। भवन्तः अपि अस्मिन् वर्गे नवं भाषणं शृण्वन्तः, किमपि नूतनं जानन्तः अस्मात् वर्गात् यदि बहिर्गच्छन्ति तर्हि लोकः विशालः अस्ति। तस्मिन् लोके भवतां सञ्चारः भवतु, भवतामपि भाषा, भवतामपि शास्त्रज्ञानं
विकासं गच्छेदिति उक्त्वा विरमामि। सर्वेभ्यः धन्यवादः। एकम् अस्माकं सर्वेषां ज्ञानार्थं श्रीराम जन्मभूमि तीर्थक्षेत्र न्यासस्य प्रमुखः चम्पतरायः महासचिवः सः मम कृते एकं पत्रं लिखित्वा प्रसादं प्रेषितवान् अस्ति। आदरणीय बंधुवर, जय श्री राम। आशा करते हैं कि प्रभु कृपा से आप परिवार सहित स्वस्थ एवं प्रसन्न होंगे। आप तथा आपके क्षेत्र के असंख्य कार्यकर्ताओं के अथक परिश्रम के परिणाम स्वरूप अयोध्या में प्रभु श्री राम लला के नूतन विग्रह की प्राण प्रतिष्ठा का आयोजन भव्य रूप में संपन्न हुआ। संपूर्ण भारत का वातावरण राममय हो गया। अयोध्या में स्थान की मर्यादा होने के कारण हम आपको प्राण प्रतिष्ठा कार्यक्रम में अयोध्या आने का निमंत्रण नहीं दे सके, क्षमा करें। श्री रामलला का प्रसाद, रामलला की मुखाकृति का चित्र तथा जिस शिलाखंड से श्री रामलला के विग्रह का निर्माण हुआ, उस शिलाखंड का छोटा टुकड़ा प्रसाद रूप में स्वीकार करें। धन्यवाद। आपका चंपत राय। एवं सः पत्रं लिखित्वा प्रेषितवान् अस्ति। अहं यत्र यत्र गच्छामि तत्र शिलाखण्डः, यया शिलया श्रीरामस्य विग्रहस्य निर्माणं जातं, निर्माणसमये शिलाखण्डः आगतः, तस्य एकखण्डं सः प्रेषितवान् अस्ति। भवन्तः सर्वे द्रष्टुं स्प्रष्टुमपि शक्नुवन्ति। हाँ। जय श्री राम। भगवन्तं श्रीरामं यतः वर्गादे वयं स्मरामः। यदा अवसरो लभ्यते तदानीं साक्षात् अयोध्यां गत्वा भगवतः श्रीरामस्य दर्शनं करिष्यामः। दर्शनं तु भविष्यति इति अस्माकम् आशा। बहुभिः दर्शनं कृतं स्यात्, केचन दर्शनं करिष्यन्ति। अयोध्यां गतवन्तः, तत्र शास्त्रस्पर्धा आसीत्। राम मंदिर निर्माणाय महती प्रतीक्षा अस्माभिः कृता। अस्माकं समेषां महत् सौभाग्यं यद्वयं श्व अक्षिभिः इदं मन्दिरम् अपश्यामः। आचार्येभ्यो वाईएस रमेश महोदयेभ्यः अपि नैके धन्यवादाः। आचार्याः अस्माभिः लब्धाः, तदर्थम् आचार्याः पौनः पुन्येन अस्माभिः अभिनन्द्यन्ते। इदं सत्रम् अस्माभिः कल्याणमन्त्रेण समाप्यते। कल्याणमन्त्रानन्तरम् एकं तत्र अस्माकं मुख्यद्वारं यत्र अस्ति तत्र सामूहिकं चित्रं भविष्यति। इतः साक्षात् वयं तत्र यास्यामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। सर्वे भवन्तु सुखिनः केवलं भवान् उक्तवान्, तदर्थं भवान् सर्वे भवन्तु सुखिनः वदतु, अनन्तरं वयं मिलित्वा वदामः। ततः सर्वे भवन्तु सुखिनः तः, नो चेत् वयं न उक्तवन्तः इति कारणेन सर्वे दुःखिनः भविष्यन्ति। अस्तु, एका पंक्ति उच्यते, तां पंक्तिं वदन्तः अनन्तरं सामूहिकं वदामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः,
पाठ भवेत्। ओम शांति शांति शांति। अत्र कति राज्येभ्यः स्मः वयम्? आहत्य सप्तदशराज्ये एतदतिरिच्य देवप्रयाग परिसरे न्यायवर्गः, श्रीगिरि परिसरे अद्वैत वेदान्त सम्पूर्ण भारतम् अहं एते चयनिताः छात्राः। आदौ लिखितपरीक्षाम् ऑनलाइन, पुनः साक्षात्कारमस्ति इति अत्र।